अथ अहल्याकृतः श्रीरामस्तोत्रम्। अहल्योवाच अहो कृतार्थास्मि जगन्निवासते पादाब्ज संलग्नरजः कणादहम् स्पृशामि यत्पद्मज शङ्करादिभिः विमृग्यते रन्धितमानसैः सदा। अहो विचित्रम् तव रामचेष्टितम् मनुष्यभावेन विमोहितम् जगत् चलस्य जस्रम् चरणादिवर्जितः सम्पूर्ण आनन्दमयोऽतिमायिकः यत्पादपङ्कज परागपवित्रगात्रा भागीरथी भव विरिञ्चि मुखान् पुनाति साक्षात् स एव मम दृक्विषयो यदास्ते किं वर्ण्यते मम पुराकृतभागधेयम् मर्त्यावतारे मनुजाकृतिम् हरिम् रामाभिधेयम् रमणीयदेहिनम् धनुर्धरम् पद्मविशाललोचनम् भजामि नित्यम् न परान् भजिष्ये यत्पादपङ्कजरजश्रुतिभिर्विमृग्यम् यन्नाभिपङ्कजभवः कमलासनश्च यन्नाम साररसिको भगवान् पुरारिः तम् रामचन्द्रमनिशम् हृदि भावयामि यस्यावतारचरितानि विरिञ्चि लोके गायन्ति नारदमुखा भव पद्मजाद्याः आनन्दजाश्रुपरिषिक्तकुचाग्रसीमा वागीश्वरी च तमहं शरणं प्रपद्ये सोऽयं परात्मा पुरुषः पुराणः एकः स्वयं ज्योतिरनन्त आद्यः मायातनुं लोकविमोहनीयाम् तत्ते परानुग्रह एष रामः अयं हि विश्वोद्भव संयमानाम् एकः स्वमाया गुणबिम्बितो यः विरिञ्चि विश्वेश्वर नाम भेदान् दत्ते स्वतन्त्रः परिपूर्ण आत्मा नमोऽस्तु ते राम तवाङ्घ्रिपङ्कजम् श्रियाधृतम् वक्षसि लालितम् प्रियात् आक्रान्तमेकेन जगत्त्रयम् पुरा ध्येयम् मुनीन्द्रैरभिमानवर्जितैः जगतामादिभूतस्त्वम् जगत्त्वम् जगदाश्रयः सर्वभूतेष्वसंयुक्त एको भाति भवान् परः ओङ्कारवाच्यस्त्वम् राम वाचामविषयः पुमान् वाच्यवाचकभेदेन भवानेव जगन्मयः कार्यकारणकर्तृत्व फलसाधनभेदतः एको विभासि राम त्वम् मायया बहुरूपया त्वन्माया मोहितधियस्त्वाम् न जानन्ति तत्त्वतः मानुषम् त्वाभिमन्यन्ते मायिनम् परमेश्वरम् आकाशवत्त्वम् सर्वत्र बहिरन्तर्गतोऽमलः असङ्गो ह्यचलो नित्यः शुद्धो बुद्धः सदव्ययः योषिन्मूढाहमज्ञाते तत्त्वम् जाने कथम् विभो तस्मात्ते शतशो राम नमस्कुर्यामनन्यधीः देव मे यत्र कुत्रापि स्थिताया अपि सर्वदा त्वत्पादकमले सक्ता भक्तिरेव सदास्तु मे नमस्ते पुरुषाध्यक्ष नमस्ते भक्तवत्सल नमस्तेऽस्तु ऋषिकेश नारायण नमोऽस्तु ते भवभयहरमेकम् भानुकोटिप्रकाशम् करधृतशरचापम् कालमेघावभासम्
कनकरुचिरवस्त्रम् रत्नवत्कुण्डलाढ्यम् कमलविशदनेत्रम् सानुजम् राममीडे स्तुत्वैवम् पुरुषम् साक्षाद् राघवम् पुरतः स्थितम् परिक्रम्य प्रणम्याशु सानुज्ञाताय यौपतिम् अहल्यया कृतम् स्तोत्रम् यः पठेत् भक्तिसंयुतः समुच्यतेऽखिलैः पापैः परम् ब्रह्मादिगच्छति पुत्राद्यर्थे पठेत् भक्त्या रामम् हृदि निधाय च संवत्सरेण लभते वन्द्या अपि सुपुत्रकम् सर्वान् कामानवाप्नोति रामचन्द्रप्रसादतः ब्रह्मज्ञो गुरुतल्पगोऽपि पुरुषस्तेऽसुरापोऽपि वा मातृभ्रातृविहिंसकोऽपि सततम् भोगैकबद्धातुरः नित्यम् स्तोत्रमिदम् जपन् रघुपतिम् भक्त्या हृदिस्थम् स्मरन् ध्यायन्मुक्तिमुपैति किम् पुनरसौ स्वाचारयुक्तो नरः ध्यायन्मुक्तिमुपैति किम् पुनरसौ स्वाचारयुक्तो नरः।